सम्भाषणसन्देशः बालमोदिनी गुणैः एव शोभते जनः रत्नाकरतरङ्गः। चन्द्रगुप्तः मगधसाम्राज्यस्य राजा। एकदा सः प्रधानामात्येन आचार्यचाणक्येन सह प्रासादगवाक्षस्य पार्श्वे उपविश्य सम्भाषणं कुर्वन् आसीत्। सम्भाषणावसरे सः चाणक्यं दृष्ट्वा मन्दहासं प्रकटयन् अवदत्, अमात्यवर्य, भवान् बुद्धिमान् कुशलश्च इति तु सत्यमेव, किन्तु इति किमर्थम् अर्धोक्तिः? यत् मनसि स्यात् तत् उच्यताम्, चाणक्यः अवदत्। चन्द्रगुप्तः कथने अनुत्साहं दर्शयन्, मास्तु आचार्य, त्यजताम् अयं विचारः इति अवदत्। पुनरपि चाणक्येन अनुरोधपूर्वकं यदा उक्तं तदा चन्द्रगुप्तः अकथयत्, श्रीमन्, भवान् कुशलः बुद्धिमान् च, किन्तु न रूपवान् इति। स्यात् नाम एतत्, किन्तु रूपमात्रेण किं वा भवेत्? गाम्भीर्येण अपृच्छत् चाणक्यः। रूपमेव प्रशस्यते लोके, रूपवेशादिकं दृष्ट्वा एव खलु आदरम् अनादरं वा दर्शयन्ति जनाः इति अवदत् चन्द्रगुप्तः। तस्य वचनं श्रुत्वा चाणक्यः प्रत्युत्तरं किमपि अवदन् भटद्वारा पाकगृहात् 2 घटौ आनायितवान्। तयोः एकः सुवर्णस्य, अपरश्च मृदः। द्वयोरपि कुम्भयोः जलं पूरयित्वा चाणक्यः राजसमक्षम् आनीतवान्। आदौ सुवर्णमये घटे स्थितं जलं राज्ञे दत्तम्। तत् किञ्चित् पीत्वा असन्तोषं प्रकटयन् चन्द्रगुप्तः, अहो, एतत्तु उष्णं जलं, शीतलं जलं दीयताम् इति भटम् आदिशत्। किं पुनरपि सुवर्णघटस्थम् एव जलं दीयताम् इति भटं वदेयम्? चाणक्यः अपृच्छत्। मास्तु, मृत्कुम्भस्थं जलं ददातु नाम सः। मृद्घटस्थं जलं भवति शीतलं, राजा अवदत्। तदा चाणक्यः अपृच्छत्, किं सुवर्णघटः नासुन्दरः? तावता राज्ञा अवगतं यत् यथा सुन्दरे सुवर्णघटे अपि स्थितं जलम् उष्णम्, असुन्दरे मृद्घटे स्थितं जलं च शीतलं, तथा जनाः गुणैः शोभन्ते, न तु सौन्दर्येण इति। अतः सः चाणक्यं क्षमाम् अयाचत्।